राम जय जय राम, श्री राम जय जय राम। नारायण समारंभां शंकराचार्य मध्यमां अस्मदाचार्य पर्यन्तां वन्दे गुरु परंपरां। श्री गुरुचरण सरोज रज निज मन मुकुर सुधार, बरनो रघुबर विमल जोदायक फलचार। ओम श्री सीतारामचंद्राभ्यां नमः उमा महेश्वराभ्यां नमो एकादश दक्षिणेश्वर धाम सरकार श्रीमते नमः। ओम श्री मद्भगवद्गीता दशमोऽध्याय। श्री भगवानुवाच भूय एव महाबाहो शृणु मे परमं वचः, यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितकाम्यया। न मे विदुः सुरगणाः प्रभवन्न महर्षयः, अहमादिर्हृदि स देवानां महर्षीणां च सर्वशः। यो मामजमनादिं च वेत्ति लोकमहेश्वरम्, असम्मूढा समर्थेषु सर्वपापैः प्रमुच्यते। बुद्धिर्ज्ञानमसम्मोहः क्षमा सत्यं दमः समः, सुखं दुःखं भवो भावो भयं चाभयमेव च। अहिंसा समता स्तुष्टिः तपोदानं यशो यशः, भवन्ति भावा भूतानां मत एव पृथग्विधाः। महर्षयः सप्त पूर्वे चत्वारो मनवस्तथा, मद्भावा मानसा जाता येषां लोके इमाः प्रजाः। एतां विभूतिं योगं च मम यो वेत्ति तत्त्वतः, सोऽविकम्पेन योगेन युज्यते नात्र संशयः। अहं सर्वस्य प्रभो मत्तः सर्वं प्रवर्तते, इति मत्वा भजन्ते मां बुधाः स्वभावसमन्विताः। मच्चित्ता मद्गतप्राणा बोधयन्तः परस्परं, कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च। तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं, ददामि बुद्धिवेगं तं येन मामुपयान्ति ते। तेषामेवानुकम्पार्थं महमज्ञानजं तमः, नाशयाम्यान् भावस्थो ज्ञानदीपेन भास्वता। अर्जुन उवाच परं ब्रह्म परं धाम परं पवित्रं परमं भवान्, पुरुषं शाश्वतं दिव्यमादिदेवं मजं विभुम्। आहुस्त्वामिषया सर्वे देवर्षि नारदास्तथा, असितो देवलो व्यासः स्वयमेव कीर्तिताः। दिव्यं पुरुष एवं स सर्वमेतदृतं मन्ये, यन्मां वदसि केशव न हि ते भगवन् व्यक्तिं विदुर्देवा न दानवाः। स्वयमेवात्मनात्मानं वेत्थ त्वं पुरुषोत्तम, भूतभावेन भूतेश दैवदेवे जगत्पते। वक्तुमर्हस्य शेषेण दिव्या ह्यात्मविभूतयः, याभिर्विभूतिर्भिर्लोकान्निमास्त्वं निमास्यं व्याप्य तिष्ठसि। कथं विद्यामहं योगिस्त्वां सदा परिचिन्तयन्, केषु केषु च भावेषु चिन्त्योऽसि भगवन्मया। विस्तरणे विस्तरेणात्मनो योगं विभूतिं च जनार्दन, भूतः कथय भूतः भूयः कथय तृप्तिर्हि, शृण्वन्तो नास्ति मे मृतं। विस्तरेणात्मनो योगं विभूतिं च जनार्दन, भूयः कथय तृप्तिर्हि, शृण्वन्तो नास्ति मे मतम्। श्रीभगवानुवाच हन्त ते कथयिष्यामि दिव्या ह्यात्मविभूतयः, प्राधान्यतः कृतश्रेष्ठः नात्यन्तो विस्तरस्य मे। अहमात्मा गुडाकेश सर्वभूताशय स्थितः, अहमादिश्च मध्यं च भूतानामस्तम् एव च। आदित्यानामहं विष्णुः ज्योतिषां रविरंशुमान्, मरीचिर्मरुतास्मि नक्षत्राणामहं शशि। वेदानां सामवेदोऽस्मि देवानामस्मि वासयः, इन्द्रियाणां मनश्चास्मि भूतानामस्मि चेतना।
रुद्राणां शङ्करश्चास्मि वित्तेषु रक्षराजसां वसूनां पावकश्चास्मि मेरुशिखरिणामहम् पुरोधसां च मुख्यं मां विद्धि पार्थ बृहस्पतिं सेनानीनामहं विस्कन्दः सरसामस्मि सागरः महर्षीणां भृगुरहं गिरावरमेकमक्षरं यज्ञानां यज्ञोऽस्मि स्थावराणां हिमालयः अस्वस्थः सर्ववृक्षाणां देवर्षीणां च नारदः गन्धर्वाणां चित्रथा सिद्धानां कपिलो मुनिः उच्चैश्वसमश्वानां विद्धि माममृतोद्भवम् ऐरावतं गजेन्द्राणां नराणां च नराधिपम् उच्चैः नराधिपम् आयुधानामहं वज्रं धेनूनामस्मि कामधुक् प्रजनश्चास्मि कन्दर्पः सर्पाणामस्मि वासुकिः अनन्तश्चास्मि नागानां वरुणो यादृशामहं पितॄणामर्यमा चास्मि यमसंयमतामतम् प्रहदाश्चास्मि दैत्यानां गालः कलयतामहं मृगाणां च मृगोन्दोऽहं वैनतेयस्य पक्षिणां पौनः पौतामस्मि रामः शस्त्रभृतामहं झखाणां मकरश्चास्मि श्रोतस्यास्मि जाह्नवी सर्गाणाम् आदिनन्तश्च मध्ये चैवाहमर्जुनो अध्यात्मविद्यानां वादा प्रेमवदा अध्यात्मविद्यानां वादः प्रौदतामहम् अक्षराणाम् अकारोऽस्मि द्वन्द्वः सामासिकस्य च अहमेवाक्षया कालो यदाताहं विश्वतो मुखः मृत्युः सर्वहरस्याहमुद्भवश्च भविष्यतां कीर्तिः श्रीर्वाक्ये नारीणां स्मृतिर्मेधाधिति क्षमा बृहत्सां तथा साम्नां गायत्री छन्दसामहं मासानां मार्गशीर्षोऽहं ऋतूनां कुसुमाकरः धूतं चलतामस्मि तेजस्तेजस्विनामहं जयोऽस्मि व्यवसायोऽस्मि सत्त्वं सत्त्ववतामहं बिखडीनां वासुदेवोऽस्मि पाण्डवानां धनञ्जयः मुनीनामप्यहं व्यासा कवीनामुष्णाकविः दण्डो दम्यतामस्मि नीतिरस्मि जिगीषितां मीनं चैवास्मि लोकानां ज्ञानं ज्ञानवतामहम् दण्डो दम्यतामस्मि नीतिरस्मि जिगीषितां मौनं चावास्मि गुह्यानां ज्ञानं ज्ञानवतामहम् यच्चापि सर्वभूतानां बीजं ददमर्जुन न चेत्तदस्ति विना यत् स्यान्मया भूतं चराचरं नान्तोऽस्ति मम दिव्यानां विभूतीनां परन्तप एष तु देशतः प्रोक्तो विभूतेर्विस्तरो मया यद्यद्विभूतिमत्सत्त्वं श्रीमदूर्जितमेव वा तत्तद्देवावगच्छ त्वं मम तेजो असंभवम् अथवा बहुरेतेन किं ज्ञातेन तावार्जुनो विष्टभ्यामहविदं कृष्णमेकांशेन स्थितो युगलः श्री ओं तत्सदिति श्रीमद्भगवद्गीतासु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विभूतियोगो नाम 10मोऽध्यायः। श्रीराम जय।